भगवते वासुदेवाय श्रीमद्भागवतं प्रथमस्कन्ध अथ प्रथमोऽध्यायः। श्रीहरिश्रीगणपते नमः। जन्माद्यस्य यतोऽन्यादितरतः चार्तेष विद्यस्वराट् तेने ब्रह्मकृताय आदिकवये मुह्यन्ति यः सूरयः तेजो वारिमृतां यथा विनिमयो यत्र त्रिसर्गो वृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोजितगैतवोऽत्र परमो निर्मत्सराणा सदा वेद्यं वार्तामत्र वस्तु शिवतं तावत्त्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परेरीश्वर सद्यो हृद्य अपरतेऽत्र कृतभिः शुश्रूषभिस्तक्षणात् निगमकल्पतरोत्किलतफलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नैमिषे अनिमिषे क्षेत्रे ऋषयः शौनकादय सत्रं स्वर्गाय लोकाय सहस्रसमरवासदाम् तयेकदा तु मुनय प्रातर्हुदाग्नय सत्कृतं सुतमासीनं पप्रच्युरितमादरा ऋषय ऊजु त्वया खलु वृषाणि सेतुहासानि चानक आख्यातान्यपुतीप्यधीतानि धर्मशास्त्राणि यान्युता यानि वेदविदां श्रेष्ठो भगवान् बादरायण अन्ये च मुनयः सूत परावरविदो विदु वेत्तत्वं सौम्य तत्सर्वं तदनुग्रहात् ब्रूयुस्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युदा तत्र तत्राञ्जसा युष्मन् भवदा यदि निश्चितं पुंसामेकान्ततश्रेय तन्न शंसितुमर्हसि प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जनाः मन्दासु मन्दमतयो मन्दभाग्याहुभद्रुताः भूरिणी भूरिकर्माणि श्रोतव्यानि विपाकशः अतः साधोऽत्र यत्सारं समुद्धृत्य मनीषया ब्रूहि न श्रद्धदानानां येनात्मा सम्प्रसीदति सूत जानासि भद्रं ते भगवान् सत्वतां पदी देवक्यां वसुदेवस्य यादो यस्य चिकीर्षया तन्न शुश्रूषमाणानामर्कस्याङ्क्यानुवर्णितं यस्यावतारो भूतानां क्षयमाय च भवाय च आपन्न संसृतिं घोर यन्नाम विवशो गृणन् ततः सद्यो विमुच्येद यल्बिभेति स्वयं वयं यल्पादसंश्रयासूत मुनयः प्रशमायनाः सद्यः पुनन्दुपसृष्टः स्वर्द्यानुप्योऽनुसेवया को वा भगवतस्तस्य पुण्यश्लोकेठ्यकर्मण शुद्धिकामो न शृण्यया यशः कलिमलावहं तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहि न श्रद्धदानानां लीलया ददता कला अदाख्याहि हरे धीमन् अवतारकथाशुभाः लीला विदधस्वैरामीश्वरस्यात्ममायया वयं तु न विधृत्याम उत्तमश्लोकविक्रमे यच्छृण्यता रसज्ञाना साधु साधु पदे पदे कृतवान् किल वीर्याणि सह रामेण केशव अधिर्मर्त्यानि भगवान् गूढकपटमानुषां कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीना दीर्घसत्रेण